ॐ विष्णवे नमः श्रीविष्णुस्तोत्रम् नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्वादिगुणभेदेन लोकव्यापारकारण नमस्ते रूपाय मात्मनि सर्वेकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्यशालिने मङ्गलात्मने यस्याावताररूपाणि यर्चयन्ति मुनीश्वरा त्वमादिपुरुषं देवं नमामि अर्थसिद्धये ऋतयोऽयं यन्न जानन्ति न जानन्ति च सूरयः तन्नमामि जगद्धेतुं समायं मायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दे तं पदाम्बुज अवापो सिद्धिं तं वन्दे कमलादवं यस्य ब्रह्मादयो देवा महीमानं न वैविधु अत्यसन्नञ्च भक्तानां तं वन्दे भक्तसङ्गिनम् यो देवस्यक्तसङ्गं शन्तानं करुणार्णव करोति यात्मना सङ्गं तं देवसङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म यज्ञकर्म सुनिष्ठतं नमामि यज्ञफलदम् कर्म प्रबोधकम् जाने लोपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं हरिरूपी महादेवा शिवरूपी जनार्दन इति लोकस्य नेतायस्तं नमामि जगद्गुरु